श्री गजेन्द्र मोक्ष स्तोत्रम श्री शुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक् जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ओम नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद्विभान्तं क्वच तत्तिरोहितम् अविद्धिदृक्साक्षु भयं तदीक्षते स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्सनो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे भिविराजते विभुः न कस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोर्हर्ति गन्तुमीरितुं यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं व्रणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदेश एव वा तथापि लोकाप्ययसंभवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरामविदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाण सुख संविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असत्ताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्न चिदूष्मपाय तत्क्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय श्वासेन सर्वतनुभृत् मनसि प्रतीत प्रत्यगदृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु शक्तैः दुष्प्रापपणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुप्रवन्ति किन्त्वाशितो रात्यपि देहमव्ययं करोतु मे दद्भृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्त्यानन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन
फल्गव्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गभस्तयोः निर्यान्ति संयान्त्यसकृत् स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनःख्नानि शरीरसर्गाः सवेन देवासुरमर्त्यतिर्यं न स्त्री न शंसो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमियामुया किम् अन्तर्बहिश्चाव्रतये भयोन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामजं ब्रह्म प्रणतोऽस्मि परं पदम् रोगरन्धितकर्माणो हृदयोग विभाविते योगिनोऽयं प्रपश्यति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्य वर्त्मने नायं वेद स्वमात्मानं यच्छक्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नयते यदोपसृपुनिखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजय सहसंस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोऽभ्य गमदासु यतो गजेन्द्रः सोऽन्तः सरश्शुरुबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं क्षौपात्तचक्रम् उत्क्षिप्साम्बुजकरं गिरमाह कृच्छ्रात् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपायो जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमूच दुस्त्रियाणां योऽसौ ग्राहः स वै सद्यः परमाश्चर्यमरूकधृक् मुक्तो देवलशापेन हुहुगन्धर्वसत्तमः सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्य तं लोकस्य पश्यतो लोकं स्वमगान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शाद् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः एवं विक्षोष्य गजयुथ पमब्जनाभस्तेनापि पार्षद्गतिगमितेन युक्तः गन्धर्वसिद्ध विबुधैरूपगीयमान कर्माद्भुतं स्वभवनं गरुडासनोगा। श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद्विभान्तं क्वच तत्तिरोहितम् अविद्धिदृक्साक्षु भयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्सनो लोकेषु पालेषु च सर्वहेतुषु
तमस्तदासीद् गहनं गभीरं यस्तस्य पारे भिविराजते विभुः न कस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोर्हर्ति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं व्रणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदेश एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरामविदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असत्ताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्न चिदूष्मपाय तत्क्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय श्वासेन सर्वतनुभृत् मनसि प्रतीत प्रत्यगदृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु शक्तैः दुष्प्रापपणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुप्रवन्ति किन्त्वाशितोरात्यपि देहमव्ययं करोतु मे दद्भृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्तयानन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्गव्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गभस्तयोः निर्यान्ति संयान्त्यसकृत् स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनःख्नानि शरीरसर्गाः सवेन देवासुरमर्त्यतिर्यं न स्त्री न शंसो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमियामुया किम् अन्तर्बहिश्चाव्रतये भयोन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामजं ब्रह्म
प्रणतोऽस्मि परं पदं। रोगरन्धितकर्माणो हृदयोग विभाविते योगिनोऽयं प्रपश्यति योगेशं तं नतोऽस्म्यहं। नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये। कदिन्द्रियाणामनवाप्य वर्त्मने नायं वेद स्वमात्मानं यच्छक्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नयते यदोपसृपुनिखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत्। तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजय सहसंस्तुवद्भिः। छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोऽभ्य गमदासु यतो गजेन्द्रः सोऽन्तः सरश्शुरुबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं खौपात्तचक्रम् उत्क्षिप्साम्बुजकरं गिरमाह कृच्छ्रात् नारायणाखिलगुरो भगवन्नमस्ते। तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपायो जहार। ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणां। योऽसौ ग्राहः स वै सद्यः परमाश्चर्यमरूकधृक् मुक्तो देवलशापेन हुहुगन्धर्वसत्तमः। सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्य तं लोकस्य पश्यतो लोकं स्वमगान्मुक्तकिल्बिषः। गजेन्द्रो भगवत्स्पर्शाद् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः। एवं वीक्षोऽस्य गजयुथ पमब्जनाभस्तेनापि पार्षद्गतिगमितेन युक्तः गन्धर्वसिद्ध विबुधैरूपगीयमान कर्माद्भुतं स्वभवनं गरुडासन। श्रीगजेन्द्रमोक्षस्तोत्रं श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि। यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवम्। यः स्वात्मनीदं निजमाययार्पितं क्वचिद्विभान्तं क्वच तत्तिरोहितम् अविद्धिदृक्साक्षु भयं तदीक्षते। स आत्ममूलो वतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्सनो लोकेषु पालेषु च सर्वहेतुषु। तमस्तदासीद् गहनं गभीरं यस्तस्य पारे भिविराजते विभुः। न कस्य देवा ऋषयः पदं विदुः जन्तुः पुनः कोर्हर्ति गन्तुमीरितुम्। यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु। दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः। चरन्त्यलोकव्रतं व्रणं वने भूतात्मभूतः सुहृदः समे गतिः। न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदेश एव वा। तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति। तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये
अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरामविदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असत्ताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्न चिदूष्मपाय तत्क्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय श्वासेन सर्वतनुभृत् मनसि प्रतीत प्रत्यगदृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु शक्तैः दुष्प्रापपणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुप्रवन्ति किन्त्वाशितोरात्यपि देहमव्ययं करोतु मे दद्भृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्तयानन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्गव्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गभस्तयोः निर्यान्ति संयान्त्यसकृत् स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनःख्नानि शरीरसर्गाः सवेन देवासुरमर्त्यतिर्यं न स्त्री न शंसो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमियामुया किम् अन्तर्बहिश्चाव्रतये भयोन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामजं ब्रह्म प्रणतोऽस्मि परं पदम् रोगरन्धितकर्माणो हृदयोग विभाविते योगिनोऽयं प्रपश्यति योगेशं तं नतोऽस्म्यहम् नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्य वर्त्मने नायं वेद स्वमात्मानं यच्छक्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नयते यदोपसृपुनिखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत्
तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजय सहसंस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोभ्य गमदासु यतो गजेन्द्रः सोऽन्तः सरश्शुरुबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं खौपात्तचक्रम् उत्क्षिप्साम्बुजकरं गिरमाह कृच्छ्रात् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपायो जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमुच दुस्त्रियाणां योऽसौ ग्राहः स वै सद्यः परमाश्चर्यमरूकधृक् मुक्तो देवलशापेन हुहुगन्धर्वसत्तमः सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्य तं लोकस्य पश्यतो लोकं स्वमगान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शाद् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः एवं विक्षोष्य गजयुथ पमब्जनाभस्तेनापि पार्षद्गतिगमितेन युक्तः गन्धर्वसिद्ध विबुधैरूपगीयमान कर्माद्भुतं स्वभवनं गरुडासन। श्रीगजेन्द्रमोक्षस्तोत्रम् श्रीशुक उवाच एवं व्यवसितो बुद्ध्या समाधाय मनोहृदि जजाप परमं जाप्यं प्राक्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशायाभिधीमहि यस्मिन्निदं यतश्चेदं येनेदं य इदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमाययार्पितं क्वचिद्विभान्तं क्वच तत्तिरोहितम् अविद्धिदृक्साक्षु भयं तदीक्षते स आत्ममूलोऽवतु मां परात्परः कालेन पञ्चत्वमितेषु कृत्सनो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे भिविराजते विभुः न कस्य देवाऋषयः पदं विदुः जन्तुः पुनः कोर्हर्ति गन्तुमीरितुम् यथा नटस्याकृतिभिर्विचेष्टतो दुरत्ययानुक्रमणः समावतु दिदृक्षवो यस्य पदं सुमङ्गलं विमुक्तसङ्गा मुनयः सुसाधवः चरन्त्यलोकव्रतं व्रणं वने भूतात्मभूतः सुहृदः समे गतिः न विद्यते यस्य च जन्म कर्म वा न नाम रूपे गुणदेश एव वा तथापि लोकाप्ययसम्भवाय यः स्वमायया तान्यनुकालमृच्छति तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपायोरुरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरामविदूराय मनश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपस्रिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषायात्ममूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असत्ताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणायाद्भुतकारणाय
सर्वागमाम्नाय महार्णवाय नमोपवर्गाय परायणाय गुणारणिच्छन्न चिदूष्मपाय तत्क्षोभविस्फुर्जितमानसाय नैष्कर्म्यभावेन विवर्जितागं स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्न पशुपाश विमोक्षणाय मुक्ताय भूरि करुणाय नमोलयाय श्वासेन सर्वतनुभृत् मनसि प्रतीत प्रत्यगदृशे भगवते बृहते नमस्ते आत्मात्मजाप्त ग्रहवित्तजनेषु शक्तैः दुष्प्रापपणाय गुणसङ्गविवर्जिताय मुक्तात्मभिः स्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामाः भजन्त इष्टां गतिमाप्नुप्रवन्ति किन्त्वाशितोरात्यपि देहमव्ययं करोतु मे दद्भृदयो विमोक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्तयानन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशम् अव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममिवातिदूरम् अनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदालोकाश्चराचराः नामरूपविभेदेन फल्गव्या च कलया कृताः यथार्चिषोऽग्ने सवितुर्गभस्तयोः निर्यान्ति संयान्त्यसकृत् स्वरोचिषः तथा यतोऽयं गुणसम्प्रवाहो बुद्धिर्मनःख्नानि शरीरसर्गाः सवेन देवासुरमर्त्यतिर्यं न स्त्री न शंसो न पुमान् न जन्तुः नायं गुणः कर्म न सन्न चासन् निषेधशेषो जयतादशेषः जिजीविषेनाहमियामुया किम् अन्तर्बहिश्चाव्रतये भयोन्या इच्छामि कालेन न यस्य विप्लवः तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वं विश्वं विश्ववेदसं विश्वात्मामजं ब्रह्म प्रणतोऽस्मि परं पदं रोगरन्धितकर्माणो हृदयोग विभाविते योगिनोऽयं प्रपश्यति योगेशं तं नतोऽस्म्यहं नमो नमस्तुभ्यं सह्यवेग शक्तित्रयायाखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदिन्द्रियाणामनवाप्य वर्त्मने नायं वेद स्वमात्मानं यच्छक्याहं धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहम्। श्रीशुक उवाच एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिदाभिमानाः नयते यदोपसृपुनिखिलात्मकत्वात् तत्राखिलामर्मयो हरिराविरासीत् तं तद्वदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजय सहसंस्तुवद्भिः छन्दोमयेन गरुडेन समुह्यमानः चक्रायुधोभ्य गमदासु यतो गजेन्द्रः सोऽन्तः सरश्शुरुबलेन गृहीतयार्तो दृष्ट्वा गरुत्मतिहरिं खौपात्तचक्रम् उत्क्षिप्साम्बुजकरं गिरमाह कृच्छ्रात् नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपायो जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिर्मुमोच दुस्त्रियाणां योऽसौ ग्राहः स वै सद्यः परमाश्चर्यमरूकधृक् मुक्तो देवलशापेन हुः गन्धर्वसत्तमः
सोऽनुकम्पित ईशेन परिक्रम्य प्रणम्य तं लोकस्य पश्यतो लोकं स्वमगान्मुक्तकिल्बिषः गजेन्द्रो भगवत्स्पर्शाद् विमुक्तो ज्ञानबन्धनात् प्राप्तो भगवतो रूपं पीतवासाश्चतुर्भुजः एवं वीक्षोऽस्य गजयुथ पमब्जनाभस्तेनापि पार्षद्गतिगमितेन युक्तः गन्धर्वसिद्ध विबुधैरूपगीयमान कर्माद्भुतं स्वभवनं गरुडासनोगा।